वर्णधर्म, तदनन्तरं भवति आश्रमधर्म। स्मार्तधर्म षड्विधः, तत्र प्रथमः भवति वर्णधर्म, तदनन्तरम् आश्रमधर्म। आश्रमाः चत्वारः: ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्यासाश्रम चेति। शतायुर्वयि मानव, मानवस्य जीवनं, मनुष्यस्य जीवनं शतवर्षाणि भवन्ति इति अस्माभिः श्रूयते। तत्र प्रारम्भतः 25 वर्षं यावत् ब्रह्मचर्याश्रम वर्तते। तदनन्तरं 25 वर्षतः 50 वर्षं यावत् गृहस्थाश्रमः भवति। तदनन्तरं वानप्रस्थाश्रमः 75 वर्षं यावत्। अनन्तरम् अवशिष्टानि यानि अतिरिच्यन्ते तानि भवन्ति सन्यासाश्रमस्य। अत्र ब्रह्मचर्याश्रमे ब्रह्मचारी किं कुर्यात्? ब्रह्मचारी कानि च कर्तव्यानि कुर्यात्? एतानि सर्वाणि अत्र धर्मशास्त्रे, न केवलं धर्मशास्त्रे, पुराणेषु, महाभारते, रामायणे अपि वर्णितानि सन्ति। ब्रह्मचारी नित्यं गुरुगृहे उषित्वा वेदाध्ययनं कुर्यात्, गुरुसेवा अपि कुर्यात्, प्रातः उत्थाय दैनन्दिनी कर्माणि कुर्यात्। एवमेव प्रकारेण ब्रह्मचर्याश्रमे ब्रह्मचारिणः विविधानि कर्माणि वर्णितानि सन्ति। ततः गृहस्थाश्रम, गृहस्थाश्रम सर्वेषु च आश्रमेषु गृहस्थाश्रमः श्रेष्ठः वर्तते। कथमिति? यथा वायुं समाश्रित्य वर्तन्ते सर्वजन्तवः, तथा गृहस्थाश्रमम् आश्रित्य वर्तन्ते सर्वजन्तवः। सर्वे च आश्रमाः गृहस्थाश्रमम् आश्रित्य जीवन धारणं कुर्वन्ति। यदि गृहस्थः शस्योत्पादनं न करिष्यति तर्हि ब्रह्मचारी धनं न लभते। सन्यासी अपि भोजनार्थं भोजनं न प्राप्नुयात्। जति अनन्तरं च जो वानप्रस्थी सोपि भोजनार्थं भोजनम् अपि न प्राप्स्यति यदि गृहस्थः धनं सस्यं च नोत्पार्जयति। अतः गृहस्थाश्रमस्य महत्त्वं सर्वे एव स्वीकुर्वन्ति। स च गृहस्थः नित्यं पंचमहायज्ञा कुर्यात्। पंचमहायज्ञे सर्वान् नृ पितृ अतिथि प्रभृतीन् स संतोषयति। गृहस्थाश्रमे गृहस्थस्य मुख्यं कर्म भवति प्रजानाम् उत्पादनम्। प्रजा उत्पादनेन, संतान संतति उत्पादनेन स वंशरक्षा करोति। वंशरक्षा यथा भवति तदर्थं स जतेत। अनन्तरं भवति तृतीयः आश्रमः वानप्रस्थाश्रमः।
वने प्रकर्षेण तिष्ठति इति वानप्रस्थः। वनप्रस्थ एव वानप्रस्थः तत्र संज्ञां दीर्घः। तृतीयः आश्रमः भवति वानप्रस्थाश्रमः। यदा गृहस्थः प्रजावान् भवति संतान संतति उत्पादनं करोति तेषां च पुत्राणां संतान संतति दृष्ट्वा एव स तृतीयाश्रमं नाम संन्यासाश्रमं गच्छति। यदा सांसारिक निस्पृहता वर्तते तदा स सांसारिक निस्पृहत्वात् निवृत्तः भूत्वा वानप्रस्थाश्रममेव गच्छति। वानप्रस्थाश्रमे सः स्वपत्नीं गृहीत्वा गच्छति अथवा एकाकी एव गन्तुं समर्थः भवति। तत्र आश्रमे स वने कुटीं कृत्वा निवसति। तत्रैव फलमूलानि उत्पाद्य स्वजीवनं यापयति। कदाचित् यदि भोजनस्य अभावः भवति ग्राममपि आगच्छति। ग्रामम् आगत्य भोजनं संगृह्य पुनः तत्र वनं स गच्छति। तदनन्तरं वर्तते तुर्याश्रमः संन्यासाश्रमः। सम्यक् न्यासः संन्यासः। अत्र सर्वाणि च द्रव्याणि संन्यस्य परमात्मनि यथा लीनः भविष्यति तदर्थं स संन्यासाश्रमे जतेत। आध्यात्मिकं चेतनां स स्वीकरोति। अत्र आश्रमे सन्यासी दंड कमंडल धारण पूर्वकं भगवती यथा चिंतनं भवति तदर्थं स सदा सर्वदा जतेत। संन्यासाश्रमानन्तरम् अपरः आश्रमः नास्ति। स्वयम् आश्रमः अन्तिमः आश्रमः इति अस्माभिः ज्ञायते। एवमेव प्रकारेण आश्रमाः वर्णिताः। स्मार्तधर्मः षड्विधः। वर्णधर्मः, आश्रमधर्मः, तदनन्तरम् आयाति वर्णाश्रमधर्मः। वर्णस्य जे धर्मः अस्माभिः उक्ताः, आश्रमस्य जे धर्मः अस्माभिः उक्ताः। अत्र वर्णाश्रमः तृतीयः भागः वर्तते स्मार्तधर्मस्य। वर्णाश्रमधर्म नाम वर्णः आश्रमः च वर्णाश्रमः। वर्णस्य ब्राह्मणादि वर्णानां कः धर्मः, के धर्माः वा विचारिताः। आश्रमाणां के धर्माः विचरिताः। अत्र वर्णाश्रम धर्मः ज वर्तते स धर्मः वर्ण विशेषेण आश्रम विशेषस्य ज धर्मः स वर्णाश्रम धर्म नाम वर्ण विशेषण मन्यताम् अयं वर्णः ब्राह्मण, आश्रमः ब्रह्मचर्याश्रमः। वर्णः आश्रमः संन्यास। एवमेव प्रकारेण वर्ण विशेषेण आश्रम विशेषस्य ज धर्मः सः वर्णाश्रम धर्मः इति अस्माभिः उच्यते। कथम एतत् अस्माभिः ज्ञातुं शक्यते? तत्र उच्यते ब्राह्मणः वर्णः
ब्रह्मचर्याश्रमे कानि कर्तव्यानि आचरेत्? ब्राह्मणः वर्णः गृहस्थाश्रमे किम् आचरेत्? तदर्थम उच्यते उदाहरण माध्यमेन यदि अस्माभिः उच्यते तत्र अर्थः स्पष्टः भवति। मन्यतां वर्णः ब्राह्मणः, आश्रमः ब्रह्मचर्याश्रम। ब्रह्मचर्याश्रमे ब्राह्मणः यदा ब्रह्मचारी भवति तदा एव ब्रह्मचर्याश्रमे ब्राह्मणः बिल्व ब्रह्मचर्याश्रमे ब्राह्मण ब्रह्मचारी दंडम धारयति, दंडम धारयति। ब्रह्मचर्याश्रमे क्षत्रियः अपि दंडम धारयति, वैश्य अपि ब्रह्मचर्याश्रमे दंडम धारयति। तत्र दंडः सर्वेषां वर्णानां कृते द्विजानां कृते एकः दंडः न भवति, भिन्नाः भिन्नाः दंडाः भवन्ति। अतः उच्यते वर्ण विशेषेण आश्रम विशेषस्य च धर्मः स वर्णाश्रम धर्म। तत्र उच्यते ब्रह्मचर्याश्रमे ब्राह्मणः बिल्लो पलाशौ दंडौ धारयति। ब्राह्मण ब्रह्मचारी कृते दंड धारणस्य नियमः वर्तते। ब्राह्मण ब्रह्मचारी बिल्व दंडम अथवा पलाश दंडम धारयति। तदेव दंडम ब्रह्मचर्याश्रमे क्षत्रियः न धारयति। तर्हि तदर्थं कः दंडः निर्धारितः? तत्र क्षत्रिय ब्रह्मचारी कृते पाटखादिरौ दंडौ निर्धारितौ। क्षत्रिय ब्रह्मचारी अर्थात क्षत्रिय वर्णः ब्रह्मचर्य आश्रम, अत्र आश्रमे क्षत्रिय ब्रह्मचारी पटदंडम छादिर दंडम वा धारयति। पाटखादिरौ ब्राह्मण क्षत्रिय दंडौ वर्तते। तदनन्तरं वर्तते वैश्यः वर्णः ब्रह्मचर्याश्रम। ब्रह्मचर्याश्रमे वैश्यस्य कृते अपि दंडः निर्धारितः वर्तते। तत्र उच्यते वैल्यो पलाशौ वैश्यस्य दंडौ। जह वैश्य ब्रह्मचारी वर्तते, वैश्य वर्णः ब्रह्मचर्याश्रमः, स वैश्यः ब्रह्मचर्याश्रमे पिल्वव वृक्षस्य दंडम धारयते अथवा उदुम्बर वृक्षस्य दंडम धारयते। अत्र पश्यन्तु वर्ण विशेषेण आश्रम विशेषस्य निर्धारणः कृतः। अर्थात ब्राह्मण ब्रह्मचारी कृते ब्राह्मण वर्णस्य ब्रह्मचारी कृते भिन्नः दंडः वर्तते, क्षत्रियस्य कृते भिन्नः दंडः वर्तते, वैश्यस्य कृते अपि भिन्नः दंडः वर्तते। पुनश्च एकम् उदाहरणं दीयते। जं दंडं ब्राह्मणादयः धारयन्ति तस्य च दंडस्य परिमाणः अपि निर्दिष्टः भवति। जह ब्राह्मण ब्रह्मचारी अर्थात ब्राह्मण वर्णः ब्रह्मचर्याश्रमे जं दंडं धारयति तस्य च दंडस्य परिमाणः पृथक् पृथक् वर्तते। जब ब्राह्मण ब्रह्मचारी बिल्व पलाश दंडौ धारयति तस्य च बिल्व दंडस्य पलाश दंडस्य वा प्रमाणः वर्तते एव। स ब्रह्मचारी ब्राह्मण ब्रह्मचारी मस्तक पर्यन्तं केशान्तकं दंडं धारयति, न तो जानु पर्यन्तं, वक्ष पर्यन्तं, मुख पर्यन्तं वा।
तस्य दंडस्य निर्धारणं कृतमेव। स ब्राह्मण ब्रह्मचारी केशांतकम दंडम धारयति। अत्र वर्ण विशेषस्य वर्ण विशेषेण आश्रम विशेषस्य अपि प्रतिपालनं भवति। तथैव जः वैश्य ब्रह्मचारी वर्तते तस्य च वैश्य ब्रह्मचारी कृते दंडस्य परिमाण अपि वर्तते, प्रमाण अपि वर्तते। स वैश्य ब्रह्मचारी नासांतकम नासा पर्यंतम दंडम धारयति। तस्य च दंडस्य उच्चता नासा पर्यंतम भवति एव। तस्य दंड भवति उदुम्बरः। सः उदुम्बर दंडम नासांतिकम नासा प्रमाण पर्यंतम धारयति। अत्र वर्ण विशेषेण आश्रम विशेषस्य धर्मः प्रतिपादितः। तथैव च क्षत्रियः वर्तते, क्षत्रियः वर्णः, आश्रमः ब्रह्मचर्याश्रमः। ब्रह्मचर्याश्रम में क्षत्रिय ब्रह्मचारी दंडम अपि धारयति। तस्य च दंडस्य अपि निर्धारणम् अस्माभिः कृतम्। स च क्षत्रिय ब्रह्मचारी ललाट पर्यंतम ललाट प्रमाण पर्यंतम दंडम धारयति। अत्र वर्ण विशेषेण आश्रम विशेषस्य धर्मः निरूपितः। तथैव यदा उपनयनं भवति ब्राह्मणस्य उपवीतः भिन्नः भवति, क्षत्रियस्य उपवीतः भिन्नः भवति, वैश्यस्य अपि उपवीतः भिन्नः भवति। ब्राह्मण ब्रह्मचारी कार्पास निर्मितम सूत्रम उपवीतम धारयति। तथैव ज क्षत्रिय ब्रह्मचारी तस्य उपनयनं भवति, स च क्षत्रिय ब्रह्मचारी स्वर्ण निर्मितम उपवीतम धारयति। अत्र पश्यन्तु वर्ण विशेषेण आश्रम विशेषस्य अपि भिन्नः भवति। तथैव जः वैश्य ब्रह्मचारी भवति स च वैश्य ब्रह्मचारी क्षण निर्मितम उपनयनम धारयति। अत्र अपि वर्ण विशेषेण आश्रम विशेषस्य अपि धर्माः अस्माभिः प्रतिपादिताः। तदनन्तरं स्मार्त धर्माः षड्विधाः। वर्णधर्मः, आश्रमधर्मः, वर्णाश्रमधर्मः, गुणधर्मः, गुणधर्म नाम राजधर्म। धर्मशास्त्रे गुणधर्म नाम राजधर्म। अत्र प्रसंगः आयाति वर्णाश्रमानन्तरम् अस्माकं विचार्य विषयः भवति राजधर्म। जो गुणधर्मः भवति षड्विध स्मार्त धर्मेषु जो गुणधर्मः भवति स एव राजधर्मः इति उच्यते। राज्ञः ज धर्मः, धर्म अर्थ कर्तव्य अर्थे प्रयुक्तः, राज्ञः ज धर्मः स राजधर्म। अस्माभिः पूर्वम् उक्तं क्षत्रिय एव राजा भवति। राजा क्षत्रियोर मध्ये को भेदः अस्माभिः प्रतिपादितः। अभिषेकादि गुणयुक्त क्षत्रियः एव राजा भवति। स च राजा प्रत्यहं व्यवहार दर्शनं कुर्यात्। अत्र धर्मशास्त्रे व्यवहार शब्दः पारिभाषिकः। व्यवहार नाम आंग्लभाषायां यद् उच्यते केस मुकद्दमा। व्यवहारालयः अस्माभिः अपि दृश्यते, कोर्ट इति उच्यते यद् उच्यते। राजा प्रत्यहं व्यवहार दर्शनं कुर्यात्। राज्ञः प्रथम कर्तव्यं भवति प्रजानां रक्षणं। प्रजानां रक्षणं कथं भवति? कः शिष्टः कः अशिष्टः, कः दुष्टः कः शिष्टः,
एतत् परिज्ञानार्थम राजा प्रत्यह व्यवहार दर्शनम कुर्यात्। व्यवहार नाम अन्य विरोधेन स्वात्म संबंधितया कथनम व्यवहार। तत्र व्यवहार से लक्षणम अस्माभिः पूर्वमेव उक्तम, पुनश्च अपि उच्यते। बि नानार्थे अव संदेह हरणम हारः उच्यते। नाना संदेह हरणात् व्यवहारः स्मृतः। राजा प्रत्यहम व्यवहार दर्शनम कुर्यात् मंत्रिभिः अमात्यैः ब्राह्मणैः विद्वज्जनैः धर्मशास्त्र अभिज्ञैः व्याकरणादि शास्त्र अभिज्ञैः ब्राह्मणैः विद्वद्भिः जनैः अपि व्यवहार दर्शनम कुर्यात्। स च राजा विनीतः भवति, कुलीनः भवति, मोहस्याः भवति, कृतज्ञः भवति। एवमेव प्रकारेण राज्ञः बहुगुणाः शास्त्रेषु प्रतिपादिताः। राजा क शिष्टः क अशिष्टः तदर्थं मंत्रिभिः सार्धं वा सभासद्भिः सार्धं व्यवहार दर्शनं कुर्यात्। यदि कश्चित् जनः अन्यैः पीडितः सन् राज्ञः समीपम् आगत्य राज्ञे प्राणिविवाकाय वा आवेदयति, तत्र व्यवहारः भवति। अर्थात विवादागतं कर्म निष्पादयितुं सः राज्ञः समीपम् आगच्छति। सः मनोगत भावं राज्ञः समीपे स्थापयति। राजा एव मंत्रिभिः सार्धं विचारं कृत्वा विमर्श्य तस्य निराकरणं करोति। अत्र च ध्येयं, राजा यदि बालः भवति तं नावमन्तव्यं, स राजा एव। अतः नावमन्तव्य बालोपि नृपः। नृपं कदापि वयम् अवमाननं न कुर्यात्। राजा यदि प्रजासु सन्तुष्टः भवति, प्रजानाम् उपरि तुष्टः भवति, तर्हि प्रजानाम् उन्नतिः भवति। यदि राजा असन्तुष्टः भवति, तेषां दुर्दिनं भवति एव। राजा प्रत्यहं स्वकर्माणि कृत्य प्रजानां यथा रक्षणं भवति तदर्थं जतेत। सः उपायान् अपि प्रयुञ्जीत। उपायाः चत्वारः भवन्ति: साम, दानं, दण्डः, भेदश्च। राजा प्रजानां रक्षणार्थम् एतान् उपायान् प्रयुक्तं कुर्यात्। प्रथमं तावत् राजा सामेन सामना प्रजा सामना सामेन सामना एव प्रजाः परिपालयति। तदनन्तरं यदि प्रजाः असन्तुष्टाः भवन्ति, तदनन्तरं स साम दानं दानेन दानैव प्रजाः वशीभूतं कुर्यात्। साम दानं दण्डः। यदि प्रजाः विक्षिप्ताः भवन्ति, तदा राजा ताञ्च दंड माध्यमेन, सामदान दंड माध्यमेन स्ववशीभूतं कुर्यात्।
स च दण्डः चतुर्विधः दिग्दण्डः वाग्दण्डः धनदण्डः वधदण्डस्य क्रमेण राजा एतान् दण्डान् नियुक्तं कुर्यात् प्रयोगं कुर्यात् प्रजानां रक्षणार्थं। तत्र वर्तते राज्यस्य षड् अंगानि। सप्तांगम राज्यमुच्यते। सप्तसु अंगेषु स्वामी नाम राजा एव श्रेष्ठ भवति। अतः राजा यथा प्रजाः सुशिक्षिताः सुसंस्कृताः भविष्यन्ति तदर्थं राजा नूनमेव चतेत। यदि शिष्टः राजा भवति तर्हि तस्य राज्ञः जसः लोके तैलबिन्दु मिवाम्भसि यथा तैलबिन्दु जलेन निपातनेन विस्तारः भवति तथैव राज्ञः जसः विस्तार्यते। यदि राजा अशिष्टः भवति शिष्टः न भवति प्रजाः प्रपीडिताः भवन्ति तर्हि राज्ञः जसः घृतबिन्दु इव घृतबिन्दु मिवाम्भसि इव संकुचितः भवति। अतः राजा प्रत्यहं प्रजानां रक्षणार्थं प्रजानां पालन पोषणार्थं दुष्टानां दमनार्थं शिष्टानां परिपालनार्थं नूनं जतेत। स राजा व्यवहारमपि दृश्यते। स राजा प्रजानां रक्षणमपि कुर्वति। एवमेव प्रकारेण राजधर्माः विचारिताः। यथा ह्यकेन चक्रेण रथस्य गतिर्न भवति अर्थात रथः एकेन चक्रेण यथा अग्रे गन्तुं न शक्नोति तथैव राजा स्वयं एकाकी स्वराज्य शासनं कर्तुं नैव सम्भवति। तदर्थं अमात्यानां सेनानां प्रजानाम् अपि आवश्यकं वर्तते। अमात्यानां सहयोगेन राजा कदापि राज्य शासनं कर्तुं नैव समर्थ भवति। राज्य शासनेन जे प्रजाः सहायभूताः भवन्ति तेषां कार्येषु सन्तुष्टः सन् राजा तेभ्यः प्रजाभ्यः वस्तूनि वस्त्राणि धनानि अपि दद्यात्। यः पुरोहितः वर्तते राजगुरुः अपि वर्तते जे तु मन्त्रिणः वर्तन्ते तान् च समीक्ष्य तेभ्यः अपि धनादीनि दद्यात्। तत्र जे सत्पात्राः सन्ति तेभ्यः सत्पात्रेभ्यः मनोनुकूलं धनं दद्यात्। सत्पात्रं कः सत्पात्र इति निर्णेतुं तत्र उच्यते न विद्यया केवलया तपसा वापि पात्रता जत्र ब्रूत मिमे चोभे तद्धि पात्रं प्रकीर्तितम्। न विद्यया केवलया
तपसा वापि पात्रता जत्र वृत इमे चोभे तद्धि पात्रम प्रकीर्तितम। अतः सत्पात्रेषु राजा धनम दद्यात्। पुनश्च उच्यते राजा जोगो क्षमिष्यात्। जोगो क्षमार्थम राजा सर्वदा जतेत। जोगो किम? अलब्धस्य लाभः जोगः। क्षमः किम? तस्य परिरक्षणं क्षमः। अलब्धस्य लाभः जोगः, जोगस्य परिरक्षणं क्षमः। अर्थात यथा धनानि अलब्धानि वस्तूनि यथा प्राप्यन्ते तदर्थम राजा सर्वदा जतेत। जानि च वस्तूनि राज्ञा प्राप्तानि तेषां च रक्षणार्थम राजा सदा सर्वदा जतेत। पुनश्च लब्धानि वस्तूनि सत्पात्रेषु दद्यात्। सत्पात्रस्य लक्षणम् अस्माभिः उक्तमेव। अतः जानि धर्माणि जानि धनानि राज्ञा प्राप्तानि तानि च वृद्धेभ्यः दद्यात्। वृद्धम नाम ज्ञान वृद्ध वय वृद्ध तेभ्य अपि धनानि दद्यात्। एवमेव प्रकारेण राज्ञः धर्मः उक्ताः। तत्रापि राजधर्मे षड्गुणाः अपि वर्तन्ते। षड्गुणाः अपि वर्तन्ते। तत्र षड्गुणाः संधिं च विग्रहं चैव जानमासनमेव च द्वैधि भावं संशयश्च षड्गुणान् उच्यते। परराष्ट्र आक्रमणेन राजा स्वराज्ये तम च राज्यं समिश्रयेत्। यदि सः स्वराज्यं वा तत् पराजितं राज्यं स्वराज्ये समिश्रयितुम् असमर्थः भवति तदर्थं राजा संधिं कुर्यात्। तदर्थं राजा संधिं कुर्यात्। संधिं नाम व्यवस्थाकरण। संधिं विग्रहं च। विग्रहं नाम अत्र धर्मशास्त्रे विग्रह शब्दस्य अर्थः भवति अपकारः। यथा शत्रुराष्ट्रस्य अपकारः भवति तदर्थं राजा सततं चेष्टेत। संधिं च विग्रहं चैव जानम। जानम नाम अत्र धर्मशास्त्रे जान शब्दस्य अर्थः भिन्नः भवति। जानम नाम उपकारः। राजा प्रजानाम् उपकारं नूनमेव कुर्यात्। तदनन्तरं भवति संधिं च विग्रहं चैव जानम आसनमेव च। आसन शब्दस्य अर्थ तत्र धर्मशास्त्रे अपि भिन्नः वर्तते। आसनं नाम उपेक्षा। शत्रु राष्ट्रं प्रति राजा कदापि उपेक्षां न कुर्यात्। यद्यपि सः दुर्बलः वर्तते तं च कदापि
उपेक्षां न कुर्यात् सः सबलः इति मत्वा स्व सैन्यं प्रबलं कुर्यात् अनेन परराष्ट्रस्य राजा दुर्बलः भवति तं च पराजितं कुर्यात् तदनन्तरं भवति द्वैधिभावं नाम सेनानां विविधीकरणं यदि परराष्ट्रं प्रति राजा आक्रमेत् तदर्थं सेनां भागद्वयेन विभक्तं कुर्यात् एकं च भागं जो मुख्यः अमात्यः वर्तते तं भारं दद्यात् पुनश्च अपरः यः सैन्यभागः वर्तते तं च गृहीत्वा स्वयमेव शत्रुराष्ट्रं प्रति आक्रमणं कुर्यात् द्वैधिभावम् अनन्तरं भवति संशयः नाम जो बलवान राजा भवति यदि स्वयं दुर्बलः भवति दुर्बलत्वात् तस्य पराजयः भवति पराजयत्वात् सः परराष्ट्रस्य राज्ञः आश्रयं नयति स एव भवति संशयः अनेन षड्गुणाः विरचिताः आलोचिताः राजा स्वयं उपायान् षड्गुणान् विचार्य एव प्रयोगं कुर्यात् अनेन स्वराष्ट्रस्य हितं भवति स्वयं अपि सुरक्षितः भवति प्रजाः अपि सुरक्षिताः भवन्ति अतः राज्ञः जे धर्माः वर्तन्ते प्रजानां रक्षणार्थं ते धर्माः गुरुत्वपूर्णाः भवन्ति एव अनेन च प्रकारेण अस्माभिः राजधर्मस्य विचारः कृतः प्रथमं तावत् अस्माभिः वर्णाश्रम धर्माः विचारिताः तदनन्तरं राजधर्माः विचारिताः अत्र जे छात्राः उपस्थिताः सन्ति ते सर्वे धन्यवादार्हाः पुनश्च अस्माकं जे आदरणीयाः संयोजकाः सन्ति तेपि धन्यवादाः ते अस्माकं भवति ते तु अस्मदीयाः अस्माकं विश्वविद्यालयस्य स्नातकोत्तर व्याकरण विभागस्य सहायक प्राचार्याः अतः ते अपि धन्यवादाः एवमेव प्रकारेण निर्धारितः विषयः अत्रैव समाप्तः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् ओम शान्ति बहुशः धन्यवादाः भवन्तः अत्र आगत्य अस्माकं छात्रान् बोधितवन्तः राजधर्माः वर्णाश्रमव्यवस्थाः इति विषयद्वयम् अधिकृत्य अत्र बहवः विचाराः यथाशास्त्रम् उपस्थापिताः तदर्थम् अस्माकं सर्वेपि शोधार्थिनः अनुगृहीताः अतः अयम् अस्य कार्यक्रमस्य संयोजकः पौनः पुण्येन आधमर्ण्यं प्रकटयति यदि छात्रों को कोई जिज्ञासा है कश्चित् जिज्ञासते तर्हि स्वीयां जिज्ञासाम् उपस्थापयितुम् अर्हति सः यदि काचित् जिज्ञासा वर्तते तत् जिज्ञासां प्रस्तोतुं यदि जिज्ञासावान् कश्चित् अस्ति तर्हि सः हस्तम् अत्र उत्थापयेत् अहं वक्तुम् अवसरं कल्पयिष्यामि